अस्मिन् दिवसे एकोनषष्टिवर्षात् पूर्व भारतं ब्रिटिश साम्राज्यात् स्वतंत्रम् अभवत्। हय राष्ट्रपति राष्ट्रं संबोधितवान् स भारते प्रगति विषये अनेकानि उदाहरणानि दत्तवान्। तानि दृष्ट्वा स भारतस्य प्रगत्यै आशान्वितः अस्ति। स भारतस्य विधायकेभ्यः किञ्चित् प्रस्तावना दत्तवान्। स अत्यन्तं सुन्दरं व्याख्यानम् अददात्। तेन सह किञ्चित् छात्रा भारतस्य विकासाय नवप्रतिज्ञा गृहीतवन्तः। राष्ट्रपति आलम्बभाषायाम् अवगत्, प्रतिज्ञा अपि आलम्बभाषायाम् आसत्। यदि स तमिलभाषायाम् अविवदिष्यत्, छात्रा अपि स्वभाषायां प्रतिज्ञाम् अग्रहिष्यन् तर्हि अतीव सुन्दरः अभविष्यत्। वयं स्वतन्त्रा किन्तु परिष्यत्। अत्र जन्म सहस्राणां सहस्रैरपि सत्तं कदाचिन् लभते जन्म मानुष्यं पुण्यसञ्चयात्। हजारों जन्मों के हजारों पुण्यकर्मों के संचय से यहाँ भारत भूमि पर मनुष्य जन्म प्राप्त होता है।